सर्वेभ्यः। अद्य समासवर्गस्य दशमः पाठः। अद्य वयं द्विगुसमासस्य द्वन्द्वसमासस्य च नियमान् उदाहरणानि च जानीमः। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। आदौ क्षमां याचे। प्रायः मासकालं यावत् वर्गेषु विच्छेदः सञ्जातः भिन्नैः कारणैः। किञ्चित् प्रवासः, किञ्चित् स्वास्थ्य समस्या, कुलदेवता पूजा इत्यादि कारणेन प्रायः एकस्मात् मासात् आरभ्य पाठाः न आसन्। अतः किञ्चिदिव पुनरावर्तनं कृत्वा अग्रे गच्छामः। समासः शुक्रवासरेषु समासानां विषये अस्माभिः अध्ययनं क्रियमाणमस्ति। अनेकस्य पदस्य एकपदीभवनं समासः इति समासस्य लक्षणम्। रामः लक्ष्मणः च वनं गच्छतः इति वाक्यं भवति, यत्र पृथक् पदानि भवन्ति। रामः लक्ष्मणः च इति पदानि योजयित्वा रामलक्ष्मणौ वनं गच्छतः इति यदा प्रयोगः क्रियते तदा सः समासः इत्युच्यते इति वयं ज्ञातवन्तः। सन्धेः समासस्य कः भेदः इत्यादि विषयानपि ज्ञातवन्तः। समासः प्राधान्येन चतुर्धा भवति। अव्ययीभावः, तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः इति समासस्य चत्वारः प्रभेदाः। तत्र आदौ अस्माभिः तत्पुरुषसमासः अधीयते। तत्पुरुषसमासे पुनः प्रभेदाः भवन्ति। सामान्यतत्पुरुषः, कर्मधारयः, द्विगुः, नैप्रभृतयः इत्येवं विभागाः तत्पुरुषसमासे सन्ति। सामान्यतत्पुरुषे सप्तप्रभेदाः भवन्ति, कर्मधारये 9 प्रभेदाः, द्विगौ 3, नैप्रभृतिषु 5 समासाः भवन्ति। सामान्यतत्पुरुषः प्रथमा, द्वितीया इत्यादि प्रभेदैः विभक्तमस्ति। पूर्वपदस्य विग्रहे पूर्वपदस्य विभक्तिम् आश्रित्य वयं प्रथमा तत्पुरुषः, द्वितीया तत्पुरुषः इत्यादि व्यवहारं कुर्मः। प्रथमा तत्पुरुषे पूर्वपदं प्रथमा विभक्तौ भवति। पूर्व, अपर, अधर, उत्तर, अर्ध इत्येतानि पदानि पूर्वं भवन्ति। उत्तरपदं तु अवयविवाचकं भवति। पूर्वं ग्रामस्य पूर्वग्रामः, अर्धं दिनस्य अर्धदिनम् इत्यादि उदाहरणानि भवन्ति। द्वितीया तत्पुरुषे पूर्वपदं द्वितीया विभक्त्यन्तं भवति। उत्तरपदं श्रित, अतीत, पतित, गत, अत्यस्त, प्राप्त, आपन्न एतेषु एकं भवति। ग्रामं गतः, ग्रामगतः, कूपं पतितः, कूपपतितः इत्यादीनि उदाहरणानि सन्ति। तृतीया तत्पुरुषे बहवः नियमाः दृष्टाः। पूर्वपदं कारणवाचकं भवति। यथा विद्यायाः कारणेन यः मान्यः, तत्र विद्यया मान्यः विद्यामान्यः इति भवति। पूर्वपदं कर्तृपदम् अथवा करणपदं भवति। उत्तरपदं च क्त प्रत्ययान्तं भवति। कालिदासेन रचितं, कालिदासरचितं, हस्तेन लिखितं, हस्तलिखितम् इत्यादि। एवमेव अन्यानि अपि उदाहरणानि सन्ति। गुडेन मिश्रः, गुडमिश्रः, पित्रा समः, पितृसमः इत्यादि। चतुर्थी तत्पुरुषे उत्तरपदं बलि, हित, सुख, रक्षित इत्येतद् भवति। अथवा अर्थशब्देन अपि चतुर्थी तत्पुरुषः भवति। बालेभ्यः अयं बालार्थः, बालार्था, बालार्थम् इत्यादि
देशाय हितं देशहितं, गवेरक्षितं गोरक्षितम् इत्यादीनि भवन्ति। पञ्चमी तत्पुरुषे पूर्वपदं पञ्चम्यन्तं भवति, उत्तरपदं भयं भीतिः भीः भीतः इत्यादि भवति। चोरात् भयं चोरभयम् इति। षष्ठी तत्पुरुषे पूर्वपदं षष्ठ्यन्तं भवति, उत्तरपदं सामान्यतः यत्किमपि भवितुम् अर्हति। देवस्य आलयः देवालयः इति उदाहरणं। सप्तमी तत्पुरुषे पूर्वपदं सप्तम्यन्तं भवति, उत्तरपदं शूर निपुण समर्थ इत्यादि अथवा शौण्ड कितव धूर्त इत्यादि भवति। अयं सामान्य तत्पुरुषः इत्युच्यते। कर्मधारय समासे नवप्रभेदाः सन्ति। तत्र पूर्वपदम् अथवा उत्तरपदं कीदृशं भवति इति आश्रित्य नामानि दीयन्ते। यत्र पूर्वपदं विशेषणं भवति सः विशेषणपूर्वपदकर्मधारयः। नीलः मेघः नीलमेघः इति। एवमेव उत्तरपदं विशेषणम् अथवा उभयमपि विशेषणं भवति। पूर्वपदम् उपमानवाचकं भवति, उत्तरपदं च साधारणधर्मं बोधयति। कुसुमम् इव कोमलं कुसुमकोमलम्। यत्र पूर्वपदम् उपमेयवाचकम् उत्तरपदम् उपमानवाचकं तत्र उपमान उत्तरपदकर्मधारयः। नरः व्याघ्रः इव नरव्याघ्रः। पूर्वपदं नाम संभावना पूर्वपदकर्मधारये नामधेयम् अ प्रॉपर नेम भवति। अवधारणा पूर्वपदकर्मधारये पूर्वपदे अवधारणं भवति। विद्या एव धनं विद्याधनम् इति। मध्यमपदलोपी समासे पूर्वपदं समस्तपदं भवति, तत्र एकस्य भागस्य लोपः भवति। शाकप्रियः पार्थिवः शाकपार्थिवः इति। मयूरव्यंसकादिषु मिसलेनियस् समासाः योजिताः सन्ति। इत्येवम् एते सर्वेपि कर्मधारय समासाः। कर्मधारय समासे पूर्व उत्तरपदयोः समानाधिकरण्यं भवति। समानं पदार्थं बोधयतः पूर्वपदम् उत्तरपदं च इति। ततः अग्रे नै प्रभृति समासाः अपि अस्माभिः दृष्टाः। तत्र पञ्चविधाः समासाः भवन्ति। नै तत्पुरुषे पूर्वपदं नै इति अव्ययं भवति। न इति निषेधार्थकम् अव्ययं। न धर्मः अधर्मः इति। यत्र उत्तरपदस्य प्रथमः वर्णः व्यञ्जनं भवति तत्र अ इति श्रूयते। यदि उत्तरपदम् अजादि उत्तरपदस्य प्रथमः वर्णः स्वरः भवति तदा तु अन् इति भवति। न आचारः अनाचारः, न आगमनम् अनागमनम् इत्यादि। कु समासे पूर्वपदं कुत्सितार्थे निन्दार्थे कु इति अव्ययं तदेव पूर्वपदं भवति। कुत्सितः पुरुषः कुपुरुषः इति। अत्रापि यदि उत्तरपदस्य आदौ स्वरः अस्ति तदा कु इत्यस्य स्थाने कत् इति भवति। कदन्नं कदश्वः इत्यादि उदाहरणानि। प्रादिसमासे पूर्वपदं प्रादिः। प्रादिः इत्युक्ते सामान्यतः उपसर्गः इति यद्वदामः स एव प्रादिः। सः पूर्वपदं भवति चेत् प्रादिसमासः। शोभनं भाषितं सुभाषितम् इत्यादि। गतिसमासे च्वि इति भवति। अभूत तद्भावे च्वि इति। गतिसंज्ञकं पूर्वपदं भवति। अशुक्लं शुक्लं कृत्वा शुक्लीकृत्य। तत्र समासे कृते त्वा प्रत्ययस्य स्थाने ल्यप् भवति। कृत्वा इत्यस्य स्थाने कृत्य इति भवति। उपपदसमासः यत्र विग्रहवाक्ये तिङन्तं भवति। समासे तु तत्र कृदन्तं भवति, विग्रहवाक्ये तिङन्तं भवति। तादृशः समासः उपपदसमासः। कुम्भं करोति इति कुम्भकारः, सूत्रं धरति इति सूत्रधारः इत्यादीनि उदाहरणानि दृष्टानि। अन्तिमः
तत्पुरुषप्रभेदः अस्ति द्विगुसमासः। द्विगुसमासे वस्तुतः त्रयः प्रभेदाः सन्ति। तद्धितार्थद्विगुः, उत्तरपदद्विगुः, समाहारद्विगुः इति। अत्र कोविदवर्गे केवलम् अत्यन्तं सरलः अस्ति समाहारद्विगुः इति। तस्य एव अध्ययनम् अस्माभिः क्रियते। अन्येषाम् अध्ययनम् अग्रे कदाचित् कुर्मः। तत्र एतादृश समाहारद्विगुसमासे पूर्वपदं संख्यावाचकं भवति, उत्तरपदं सुबन्तं भवति। सो संख्यावाचकेन सुबन्तस्य समासः तत्र समाहारः इति विग्रहवाक्ये भवति। त्रयाणां लोकानां समाहारः त्रिलोकी। तत्र त्रिलोक एतयोः समासः त्रिलोकी। पञ्चानां वटानां समाहारः पञ्चवटी। नवानां रात्रीणां समाहारः नवरात्रम्। पञ्चानाम् अङ्गानां समाहारः पञ्चाङ्गम्। एतानि प्रसिद्धानि समाहारद्विगुसमासस्य उदाहरणानि सन्ति। अत्र केचन अंशाः, विशेषांशाः ज्ञातव्याः भवन्ति। प्रथमं किं? समाहारः इत्युक्ते किं? समाहारः इत्युक्ते समूहः इत्यर्थः, a group. So त्रयाणां लोकानां समाहारः. So Triloki means the three worlds taken together as a group. So Panchavati. So a group of 5 vatas, vatavrikshaha, banyan trees ityarthaha. Pancha वटवृक्षा, पञ्चानां वटवृक्षाणां समूहः स एव समाहारः इत्युच्यते। एवं नवानां रात्रीणां समाहारः, a group of 9 nights is नवरात्रम्। पञ्चानां अङ्गानां समाहारः, a group, a collection of 5 angas, 5 components. तत्र पञ्चाङ्गे तिथिः, वासरः, नक्षत्रं, योगः, करणम् इत्येवं पञ्च अङ्गानि भवन्ति। अतः पञ्चानाम् अङ्गानां समाहारः पञ्चाङ्गम् इति भवति। एवं समाहारः इत्युक्ते समूहः। अयं समासः तत्रैव भवति यत्र समूहः इत्यर्थः विवक्षितः। So समाहारद्विगु happens when the Purvapada is a Sankhya-vachaka and we intend to convey a group of that number of things. So it can be anything. Tadrishah Samaharah, Tadrishah Samasah Samahara Dviguhu ityuchyate. Atra pashyamah chet samuhah sarvada ekah eva. So a group, when you are grouping different things, different number of things into one, the group is one. Even though the components are many, tatra samuhaha tu ekaha. Ataha samaharadviguhu sarvada ekavachanantaha eva bhavati. Tatra dvivachanam va bahuvachanam va na bhavati. Ekavachanantam eva bhavati. Okay. ततः अन्यः नियमः अस्ति लिङ्गस्य विषये। समाहारद्विगुसमासे सामान्यतः स्त्रीलिङ्गम् अथवा नपुंसकलिङ्गं भवति। वस्तुतः नपुंसकलिङ्गम् एव भवेत्। समाहारः, it is a group which does not have a linga. अग्रे समाहारद्वन्द्वसमासे पश्यामः। समाहारद्वन्द्वसमासः सर्वदा नपुंसकलिङ्गे एव भवति, because a group is by default neuter. किन्तु विशेषनियमः अस्ति इत्यतः समाहारद्विगुः कदाचित् स्त्रीलिङ्गे भवति, कदाचित् नपुंसकलिङ्गे। कथं ज्ञायते?
प्रयोगमाश्रित्य एव ज्ञायते तत्र कोऽपि नियमः नास्ति there is no rule which can state where it is strilinga and where it is napumsakalinga purely depending on the prayoga yatha त्रिलोकी इति स्त्रीलिंगे एव प्रयोगः पंचवटी इति स्त्रीलिंगे नवरात्रम् इति नपुंसके पंचांगम् इति नपुंसके किमर्थम् इति पृच्छ्यते चेत् तत्र उत्तरं नास्ति so it is purely depending on prayoga how it is in use katham shishtaihi prayuktam tatha सामान्यतः स्त्रीलिंगे नपुंसकलिंगे भवति पुल्लिंग प्रयोगाः अत्यन्तं विरलाः there are very few cases where samahara dvigu is in pullinga okay saptahaha iti bhavati saptanam anham samaharaha saptahaha iti kadachit pullinge bhavati kintu samanyatah स्त्रीलिंगे अथवा नपुंसकलिंगे भवति तत्र अभ्यासादेव ज्ञायते कुत्र स्त्रीलिंगम् अस्ति कुत्र नपुंसकलिंगम् अस्ति इति अस्तु नवरात्रि इत्युच्यते सः तु भ्रमः एव तत्र रात्रि शब्दः अस्ति इत्यतः प्रादेशिकभाषासु नवरात्रि इति कथ्यते संस्कृते शुद्धं रूपं तु नवरात्रं नवरात्रोत्सवः नवरात्र उत्सवः नवरात्रोत्सवः इत्येव नवरात्रं तत्र तत्सम्बद्धः उत्सवः नवरात्रि इति संस्कृते नास्ति नवरात्रम् इत्येव अवगतम् अयं समाहार द्विगुसमासः किञ्चित् अभ्यासं कुर्मः त्रयाणां भुवनानां समाहारः ये वक्तुम् इच्छन्ति हस्तम् उन्नयन्तु लता भगिनी नमस्ते भगिनी त्रिभुवनं त्रयाणां भुवनानां समाहारः त्रिभुवनं सम्यक् अष्टानाम् अध्यायानां समाहारः अविनाश अष्टाध्यायी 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 प्रसिद्धः व्याकरणग्रन्थः अष्टाध्यायी तत्र अष्ट अध्यायाः सन्ति अत एव तस्याः नाम अष्टाध्यायी अष्टन् अध्याय इति भवति अष्टन् इत्यत्र नकारस्य लोपः अष्ट अध्याय सवर्णदीर्घे कृते अष्टाध्याय स्त्रीलिंगे प्रयोगः अस्ति इत्यतः अष्टाध्यायी पंचानां पात्राणां समाहारः मोहन महोदय पंचपात्र पंच पंचपात्रं सम्यक् पंचपात्रं पंचानां पात्राणां समाहारः पंचपात्रम् पंचानां रात्रीणां समाहारः जयश्री भगिनी नमस्ते भगिनी पंचरात्रं पंचरात्रम् उत्तमं सप्तानाम् अह्नां समाहारः किशोर महोदय सप्ताहः सम्यक् तत्र पुल्लिंगे प्रयोगः अस्ति सप्ताहः a week is a group of 7 days अहन् शब्दः तस्य दिनम् इत्यर्थः सप्त दिनानां समाहारः सप्ताहः इत्यर्थः चतुर्णां युगानां समाहारः महादेवन महोदय चतुर्णां युगानां समाहारः चतुर्युगम् so महायुगम् इत्यपि कथ्यते चतुर्युगम् a group of 4 yugas कृत त्रेता द्वापर कलि इति चत्वारः युगाः सन्ति तेषां समूहः चतुर्युगम् इत्येवं समाहार द्विगुसमासः द्विगुसमासे
तावदेव अस्ति वस्तुतः द्विगुसमासे ज्ञातव्याः अंशाः इतोपि बहवः सन्ति अग्रिमस्तरे इदानीं तु सामान्यतः प्रसिद्धानि उदाहरणानि समाहारद्विगोः एव भवन्ति इत्यतः एतानि उदाहरणानि दीयन्ते एतेषाम् अभ्यासं कुर्वन्तु अग्रे अन्यविध समासानां ज्ञानं प्राप्तुं शक्यते अनेन तत्पुरुष समासः समाप्तः तत्पुरुषे सामान्य तत्पुरुषः कर्मधारयः द्विगुः नै प्रभृतयः इत्येवम् अन्तर्भेदाः सन्ति सर्वेषामपि प्राथमिकज्ञानम् अस्माभिः प्राप्तम् अग्रिमः समासः अस्ति द्वन्द्वसमासः इति द्वन्द्वसमासः द्वन्द्व इत्यस्य चार्थे द्वन्द्वः इति सूत्रमस्ति पाणिनेः सूत्रं चार्थः च इति वयम् उपयोगं कुर्मः तस्य अर्थः समावेशः अथवा योजनं यत्र भिन्न भिन्न पदार्थाः सन्ति तेषाम् एकस्यामेव क्रियायां वा एकस्मिन्नेव पदार्थे वा समुच्चयः समावेशः अथवा योजनं क्रियते सः द्वन्द्वसमासः इति सामान्यतः उच्यते द्वन्द्वसमासः द्विविधः भवति इतरेतरयोगः समाहारः इति द्वेधा द्वन्द्वसमासः भवति तत्र इतरेतरयोगः इत्युक्ते अवयवाः पृथक् पृथक् भवन्ति so you are bringing together different components the components still remain as individuals you are still identifying them separately as individuals tatra itaretara dvandvah iti udaharanam ramascha krishnascha ramakrishnau tatra ramakrishnau iti dvivachanena eva dvau stah iti ज्ञायते एकः रामः अपरः कृष्णः रामकृष्णौ गच्छतः गच्छतः इति गमनक्रियायां रामस्य कृष्णस्य उभयोः मिलित्वा अन्वयं कुर्मः तथापि रामः पृथगस्ति कृष्णः पृथगस्ति इति ज्ञायते एवमेव ब्रह्मा च विष्णुः च महेश्वरः च ब्रह्म विष्णु महेश्वराः रामश्च लक्ष्मणश्च भरतश्च शत्रुघ्नश्च राम लक्ष्मण भरत शत्रुघ्नाः यावन्तः वा पदार्थाः भवन्तु ते सर्वेपि पृथक् पृथक् एव भवन्ति चेत् इतरेतरद्वन्द्वः समाहारद्वन्द्वे तु किं क्रियते समूहः क्रियते यथा समाहारद्विगुसमासे एवं समाहारद्वन्द्वे we bunch them as a group and the group is identified as one it is like the saying the trees and the wood or the forest so forest is nothing but a group of trees but you are not identifying them separately as individual trees you are identifying them as a single object which is a forest evameva atra avayavaha samudaye antarhitaha the different components blend to form a single mass or a single group that is called samahara dvandva अतः किं भवति अत्र एकवचनम् एव भवति पाणिपादम् पाणी च पादौ च two legs and two hands so actually there are many but in panipadam we are referring to them as a group rathikashvaroham rathikaah cha ashvarohaah cha rathikaah ye rathe उपविश्य युद्धं कुर्वन्ति ते रथिकाः ये अश्वम् आरुह्य युद्धं कुर्वन्ति ते अश्वारोहाः तेषां समूहः रथिकाश्वारोहम् so it is the whole of the army which consists of those who are
fighting in chariots and those who are fighting on horses. So together it is a group of the charioteers and the horse riders. Putra pautram, putrascha pautrascha. So many sons and many grandsons. Together all the descendants you are referring to as one group, putra pautram. एवं समाहारद्वन्द्वे एकः एव समुदायः भवति, इतरेतरद्वन्द्वे अवयवाः पृथक् पृथक् भवन्ति इति भेदः उभयोः द्वन्द्वयोः। इदानीं पृथक् उदाहरणं पश्यामः। इतरेतरद्वन्द्वः, तत्र सुबन्तः सुबन्तः, तत्र कोऽपि नियमः नास्ति किं भवेत् इति। द्वौ सुबन्तौ वा भवितुम् अर्हतः, अनेके वा सुबन्ताः भवन्ति द्वन्द्वसमासे। It can be 2 or 3 or 4 or as many. तत्पुरुषसमासे अस्माभिः दृष्टं द्वयोः द्वयोः एव समासः भवति इति, किन्तु द्वन्द्वसमासे बहूनामपि पदानां मेलनम् एकस्मिन्नेव काले भवितुं शक्यते। रामः च कृष्णः च रामकृष्णौ, सीता च रामः च सीतारामौ, लक्ष्मीः च सरस्वती च लक्ष्मी सरस्वत्यौ, ब्रह्मा च विष्णुश्च देवी च ब्रह्म विष्णुदेव्यः। अत्र समासकरणे सामान्यनियमाः सन्त्येव। कः सामान्यनियमः? प्रातिपदिकं स्वीकर्तव्यं। राम कृष्ण, सीता राम, लक्ष्मी सरस्वती, ब्रह्मन् विष्णु देवी। तत्र ब्रह्मन् इत्यत्र नकारस्य लोपः भवति, ब्रह्म विष्णु देवी। अत्र प्रश्नः इदानीं किं लिङ्गं किं वचनम् इति प्रश्नः भवति। तत्र अन्तिमपदस्य लिङ्गं स्वीकरणीयं। यत्र द्वन्द्वः क्रियते तत्र अन्तिमपदस्य यत् लिङ्गं। सो राम कृष्ण, तत्र कृष्ण इत्यस्य पुल्लिङ्गम्, अतः रामकृष्ण इत्यपि पुल्लिङ्गम्। सीता च रामश्च इत्यत्र रामः इति पुल्लिङ्गम्, अतः सीतारामौ इत्यपि पुल्लिङ्गम्। लक्ष्मीश्च सरस्वती च, अत्र सरस्वती इति उत्तरपदम् अन्तिमपदं स्त्रीलिङ्गे अस्ति, अतः लक्ष्मी सरस्वत्यौ। अत्र पश्यन्तु, ब्रह्मा विष्णुः देवी, अत्र पदद्वयं पुल्लिङ्गे अस्ति, किन्तु अन्तिमं पदं तु स्त्रीलिङ्गे अस्ति, अतः ब्रह्म विष्णुदेव्यः इति स्त्रीलिङ्गे भवति। अन्तिमपदस्य यत् लिङ्गं तदेव लिङ्गं समासस्य समस्तपदस्य अपि भवति इति प्रथमः नियमः। वचनं किं भवति? यावन्तः पदार्थाः सन्ति तावत् वचनं भवति। रामः इति एकः, कृष्णः इति एकः, आहत्य द्वौ, अतः द्विवचनं। पुल्लिङ्गं द्विवचनं। सीता इति एका, रामः इति एकः, अतः सीतारामौ इत्यत्र द्विवचनं भवति। एवं लक्ष्मीः एका, सरस्वतीः एका, अतः द्विवचनम्। अत्र तु ब्रह्मा विष्णुः देवी त्रयः पदार्थाः सन्ति, अतः बहुवचनम्। अन्तिमपदस्य लिङ्गम् आश्रित्य लिङ्गं चिन्तनीयं। कति पदार्थाः सन्ति इति दृष्ट्वा वचनं करणीयम्। देवी देव्यौ देव्यः, ब्रह्म विष्णु देवी इति स्त्रीलिङ्गं, बहुवचने ब्रह्म विष्णु देव्यः इति भवति। अवगतं वा? अत्र केऽपि प्रश्नाः सन्ति वा इतरेतरद्वन्द्वसमासे? अग्रे एतत् पश्यामः। समाहारद्वन्द्वसमासे
अत्रापि सुबन्ताः एव भवन्ति किन्तु समुदायः भवति पुत्राश्च पौत्राश्च एतेषां समाहारः पुत्रपौत्रम् काकाश्च उलूकाश्च एतेषां समाहारः काकोलूकम् काक उलूक काक crows उलूक owls so काकोलूकम् पञ्चतन्त्रे एकं तन्त्रं भवति काकोलूकीयम् इति काकानाम् उलूकानां च सम्बद्धं काकोलूकीयम् इति तत्र अर्थः काकोलूक इत्यस्मात् तत्र तद्धितप्रत्ययः अस्ति सो क्रोस् एंड औल्स् इत्यर्थः पाणी च पादौ च एतेषां समाहारः पाणिपादम् hands and feet दासी च दासश्च अनयोः समाहारः दासीदासम् अत्र समाहारद्वन्द्वे सर्वदा नपुंसकलिङ्गम् एव भवति एकवचनम् एव भवति because it is a group whatever the number of components it is always ekavachana and it is always napumsakalinga only samahara dvigu can be in strilinga or napumsakalinga samahara dvandva is always in napumsakalinga only napumsakalingam eva bhavati ekavachanam eva bhavati atah dvandva samase समासस्य अभिज्ञानं वचनम् आश्रित्य कर्तुं शक्यते यत्र एकवचनम् अस्ति अपुंसकलिङ्गम् एकवचनं तत्र समाहारद्वन्द्वः इतरेतरद्वन्द्वे तु मिनिमम द्विवचनं भवति इतरेतरद्वन्द्व since there are at least two components it can be only द्विवचन or बहुवचन समाहारद्वन्द्वे एकवचनं भवति इतरेतरद्वन्द्वे द्विवचनम् अथवा बहुवचनं भवति अतः तदाधारेण एव समासस्य अभिज्ञानं कर्तुं शक्यते इदानीम् अत्र अभ्यासं कुर्मः समस्तपदं वक्तव्यं चैत्रश्च वैशाखश्च चैत्रः वैशाखः इति ऋतुद्वयं षड् ऋतवः भवन्ति तत्र ऋतुद्वयम् अस्ति चंद्रशेखरन महोदय चैत्रवैशाख समस्त अत्र चैत्रवैशाखः चैत्रवैशाखौ इति वक्तव्यं वा सम्यक् सम्यक् सो वैशाखः इति पुल्लिङ्गम् अतः पुल्लिङ्गं द्विवचनं चैत्रवैशाखौ गंगा च यमुना च अविनाश महोदय गंगा यमुना यमुने गंगा यमुने सम्यक् गंगा यमुने यमुना इति स्त्रीलिङ्गं तस्य द्विवचनं गंगा यमुने उत्तमं शिवश्च पार्वती च उमा भगिनी शिव पार्वत्ये पार्वती इत्यस्य द्विवचनं शिवपार्वत्यौ शिवपार्वत्यौ उत्तमं पार्वती पार्वत्यौ शिवपार्वत्यौ इति स्त्रीलिङ्गे द्विवचनं लक्ष्मीश्च नारायणश्च रघुपति महोदय लक्ष्मी नारायणौ लक्ष्मी नारायणौ अत्र नारायणः इति पुल्लिङ्गे द्विवचन अन्तं लक्ष्मी नारायणौ उत्तमं घटश्च पटश्च अनयोः समाहारः रामनाथन महोदय घटपटौ समाहारः अनयोः also will take effect. no that's not there so समाहारः इत्युक्ते एकवचनं नपुंसकलिङ्गम् Okay.
घटपटम् घटपटं सम्यक् यत्र समाहारः तत्र निस्सन्देहं नपुंसकलिङ्गे एकवचनं घटपटं घटश्च पटश्च so घट is a pot pata is a cloth okay तर्कशास्त्रे घटः पटः इति प्रसिद्धं तत्र तयोः समाहारः घटपटम् अत्र विग्रहवाक्ये सर्वनामपदं किमपि उपयोक्तुं शक्यते घटश्च पटश्च तयोः समाहारः एतयोः समाहारः अनयोः समाहारः चिन्ता नास्ति अहिश्च नकुलश्च अनयोः समाहारः श्रीमती भगिनी you have to unmute yourself अहिश्च नकुलम् अहिश्च नकुलम् अहिश्च इत्यत्र अहिः अहिः इत्युक्ते सर्पः तत्र प्रातिपदिकं किम् अहिः प्रातिपदिकम् अहि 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 अहिनकुलम् अहिनकुलं सम्यक् अहिनकुलम् अहिः इत्युक्ते सर्पः हरिशब्दवत् इकारान्तः पुल्लिङ्गः अहिः नकुलः स्नेक् एंड मंगूस सो अहिनकुलम् इति भवति समाहारः उत्तमम् इदानीं विग्रहवाक्यं वक्तव्यं कानिचन वाक्यानि सन्ति तत्र यत् यः समासः अस्ति अत्र द्विगुः अपि भवति द्वन्द्वः अपि भवति समाहारद्वन्द्वस्य समाहारद्विगोः कः भेदः यत्र संख्या अस्ति तत्र समाहारद्विगुः यत्र तु पृथक् पृथक् पदार्थद्वयम् अस्ति तत्र समाहारद्वन्द्वः इति अत्र सर्वेषां समासानाम् उदाहरणानि सन्ति नारदमहर्षिः त्रिभुवने सञ्चरितुं शक्तः त्रिभुवने इत्यस्य विग्रहः उमादेवी त्रयाणां भुवनानां समाहारः त्रिभुवनं तस्मिन् we have to तस्मिन् सम्यक् कः समासः द्विगुसमासः उत्तमं त्रिभुवने इत्युक्ते सः त्रिषु अपि लोकेषु सञ्चरितुं शक्तः इत्यर्थः त्रयाणां भुवनानां समाहारः त्रिभुवनं तस्मिन् द्विगुसमासः विनायकः त्रिलोकीं परिक्रान्तवान् त्रयाणां लोकानां ताम् त्रयाणां लोकानां ताम् इति भवेत् किं तां भवेत् समाहारः त्रयाणां लोकानां समाहारः त्रयाणां लोकानां समाहारः तां द्विगुसमासः उत्तमं त्रयाणां लोकानां समाहारः त्रिलोकी ताम् सो सः he went around the three worlds प्रसिद्धा कथा अस्ति किल सः पार्वती परमेश्वरौ एव प्रदक्षिणीकृत्य त्रिलोकी सञ्चारं समापितवान् ब्रह्म विष्णु महेश्वराः त्रिमूर्तयः सन्ति सुजाता ब्रह्माश्च विष्णुः च महेश्वरः च कः समासः इतरेतरद्वन्द्वः उत्तमम् इतरेतरद्वन्द्वः ब्रह्मा च विष्णुः च महेश्वरः च तत्र पृथक् पृथक् अपि लेखितुं शक्यते विष्णुः च इति सन्धिं कृत्वा विष्णुश्च इत्यपि लेखितुं शक्यते ब्रह्मा च विष्णुः च महेश्वरः च ब्रह्म विष्णु महेश्वराः इतरेतरद्वन्द्वः राजकुमारी दासीदासेन सह पतिगृहं गता महादेवन महोदय
दासी च दासश्च दासी दासौ नो दासी एकवचनमस्ति दासी दासः तेन दासी दासेन समाहारः एकवचनमस्ति इत्यतः समाहारः कर्तव्यः समाहार ओ दासी च दासश्च अनयोः समाहारः दासी दासं तेन दासी दासेन सम्यक् सो दासी समाहारद्वन्द्वः आम् समाहारद्वन्द्वः तत्र एका दासी एकः दासः इत्यपि भवितुमर्हति अथवा दास्यश्च दासाश्च बहवः दास्यः राजकुमारी सा अतः दास्यः च दासाः च तत्तु ज्ञातुं न शक्यते एकः वा बहवः वा इति तेषां समाहारः दासी दासम् इति समाहारद्वन्द्वः तेन सह so the princess went to her husband's house along with the group of her servants dasyah dasaah tesham samaharah the moment you see ekavachana you have to put samahara yatra ekavachanantam asti tatra samaharah vaktavyah eva yatohi tadvina ekavachanatvam na bhavati lakshmi saraswatyau dhanasya विद्यायाः च अधिदेवते अनन्तकृष्णन् महोदय लक्ष्मीश्च सरस्वती च लक्ष्मी सरस्वत्यौ इतरेतरद्वन्द्वः सम्यक् लक्ष्मीश्च सरस्वती च लक्ष्मी शब्दे विशेषः विसर्गः भवति जानीयुः यथा सामान्यतः ईकारान्ते नदी नद्यौ नद्यः गौरी गौर्यौ गौर्यः इति किन्तु लक्ष्मी शब्दे विशेषः लक्ष्मीः लक्ष्म्यौ लक्ष्म्यः अतः लक्ष्मीः च सरस्वती च लक्ष्मी सरस्वत्यौ इतरेतरद्वन्द्वः वैयाकरणाः अष्टाध्यायीं परिशीलयन्ति रामनाथन् महोदय अष्टानाम् अध्यायाम् ताम् अष्टानाम् अध्यायानाम् ग्रूप् समाहारः ताम् अष्टानाम् अध्यायानां समाहारः अष्टाध्यायी ताम् पठन्ति इत्यर्थः उत्तमम् भक्तः सप्तशत्याः पारायणं करोति सप्तशती दुर्गा सप्तशती इति अत्यन्तं प्रसिद्धा अस्ति राधा भगिनी शतानां समाहारः सप्तशती तस्याः उत्तमं सप्तानां शतानां समाहारः सप्तशती तत्र सप्तशतानि सन्ति 700 वर्सेस् अतः सप्तशती सप्तानां शतानां समाहारः सप्तशती तस्याः सप्तशत्याः वत्स पाणिपादं प्रक्षाल्य आगच्छ बहुवारम् इदं पदं दृष्टं किन्तु अस्य समासस्य बहु प्रसिद्धेषु उदाहरणेषु इदम् अन्यतमम् अतः मोहनन् महोदय पाणिपादम् पाणि च पादौ च समूहः समाहारः एतेषां समाहारः पाणि च पादौ च एतेषां समाहारः पाणिपादम् हस्तौ पादौ च प्रक्षाल्य आगच्छ इत्यर्थः मानवः क्रोधोद्वेगभयैः विमुक्तः भवेत् लता भगिनी क्रोधः क्रोधश्च उद्वेगश्च
भयश्च भयं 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 च तैः तैः उत्तमं क्रोधश्च उद्वेगश्च भयञ्च क्रोधोद्वेगभयानि तैः क्रोधोद्वेगभयैः उत्तमं जयश्री भगिनी भीमार्जुनौ उभावपि शूरौ एव इतरेतरद्वन्द्वः भीमश्च अर्जुनश्च सम्यक् भीमश्च अर्जुनश्च भीमार्जुनौ इतरेतरद्वन्द्वः गुरवे फलपुष्पं समर्पयामः प्रिया भगिनी फलश्च पुष्पश्च एतेषां समाहारः नपुंसकलिङ्गशब्दाः समाहारद्वन्द्व समाहार फलं च अथवा फलं च फलानि पुष्पं च एतेषां समाहारः यदि एकवचने उच्यते फलं च पुष्पं च एतयोः समाहारः किन्तु सामान्यतः एकं फलम् एकं पुष्पम् इति न दीयते अतः फलानि च पुष्पाणि च एतेषां समाहारः उत्तमं फलानि च पुष्पाणि च एतेषां तेषां वा समाहारः फलपुष्पं तत् उत्तमं धर्मार्थकाममोक्षाः पुरुषार्थाः उमादेवी भगिनी धर्मश्च अर्थश्च कामश्च मोक्षश्च सम्यक् मोक्षश्च so idu I am really not able to find out samahara and itaretara how to identify. I'm not able to get it. If it is ekavachana it is samahara dvandva, if it is dvivachana or bahuvachana it is itaretara dvandva. Okay, then itaretara dvandvaha samyak. So if you see right here, so bhimarjunau dvivachana, so itaretara dvandva, phala pushpam ekavachana, so samahara dvandva. Here dharmartha kama mokshaah bahuvachana, so itaretara dvandva. Thank you. So samahare sarvada ekavachanam bhavati, अन्यद् वचनम् अस्ति चेत् निश्चयेन इतरेतर द्वन्द्वः धर्मश्च अर्थश्च कामश्च मोक्षश्च धर्मार्थ काम मोक्षाः। अद्य वयं द्विगुसमासं द्वन्द्वसमासं च अधीतवन्तः। तत्र समाहारद्विगुः, तत्र संख्यावाचकं पूर्वपदं भवति, सुबन्तम् उत्तरपदं भवति, समस्तपदम् एकवचनान्तं भवति, सामान्यतः स्त्रीलिङ्गे अथवा नपुंसकलिङ्गे भवति। त्रयाणां लोकानां समाहारः त्रिलोकी, त्रयाणां भुवनानां समाहारः त्रिभुवनम् इत्यादि उदाहरणानि भवन्ति। द्वन्द्वसमासे प्रभेदद्वयमस्ति, इतरेतरद्वन्द्वः समाहारद्वन्द्वः इति। इतरेतरद्वन्द्वे सुबन्तद्वयम् अथवा बहवः सुबन्ताः भवन्ति। उत्तरपदस्य, उत्तरपदम् इत्युक्ते अन्तिमं यत् पदं तस्य लिङ्गं समस्तपदस्य भवति। कति पदार्थाः सन्ति इति दृष्ट्वा वचनं भवति, द्विवचनम् अथवा बहुवचनं भवति। रामकृष्णौ, दुर्गा लक्ष्मी सरस्वत्यः इति उदाहरणं भवति। समाहारद्वन्द्वे अपि सुबन्ताः भवन्ति, द्वौ वा बहवः वा भवन्ति। तत्र समस्तपदम् एकवचने एव भवति, नपुंसकलिङ्गे एव भवति। पाणिपादं, घटपटम् इत्यादि उदाहरणानि भवन्ति।
एवं द्वन्द्वसमासः द्विगुसमासश्च अधीतः. The word Dashavatara, Mm. since the avatars are all different and not together, will it belong to any of these samasas? Dashavataraha is a Karmadharaya samasa. Okay, so I'll come to it shortly. That is one point I wondered whether to include or not, but I'll tell you. Just a moment. I'll look at the other questions and come back to this. It's a very important this one. Mahadevan Mahodaya. I have one question in the Samahara Dvandva. Should there be a relationship, some sambandha between the items that we put together? For instance, you say Kakashcha, Kulukashcha, but can it be any two items, or should there be a sambandha? Can be. See, sambandha is through in Dvandva samasa, in any samasa, there should be a sambandha. This particular case, there is, you have to, whenever you do a samasa, you are together, especially Dvandva samasa, you are together applying them to some kriya. Okay. So, tadrishaha sambandha, but otherwise, as in, there is no rule as in of a particular word. Yatra militva kutrachid anvayah kriyate tatra dvandva samasah bhavati. But there are specific rules where it will be compulsorily samahara dvandva. Samanyataha, I mean, for general this one, you can either do itaretara or samahara according to your wish. If you want to represent two objects as, for example, ghatascha patascha, ghata patau. If you want to represent as two individuals, you can say ghata patau. Or if you want to represent it as a group, you can say it as ghata patam. So, samanyataha विवक्षामाश्रित्य इतरेतरद्वन्द्वः वा समाहारद्वन्द्वः वा भवति. किन्तु केषुचित् विशिष्टपदेषु समाहारः एव भवति, इतरेतरद्वन्द्वः न भवति. सो तदर्थं सूत्राणि सन्ति. These things like काकोलूकम् or अहिनकुलं, येषां विरोधः शाश्वतिकः, where there is a natural enmity between two things, like say snake and mongoose or cat and mouse. So such things we do only samahara, you cannot do itaretara. Saha niyamah asti. Tatra sambandhaha tesham parasparam virodhaha eva sambandhaha. Evameva. In Dati Samasa, Shuklam, Ashuklam Shukli Krutva, we say Ashuklam Shuklam Krutva Shukli Krutya. But it can also be Shuklam Ashuklam Krutva. Is there a? No. That is not done, isn't it? That is not there in Prayoga, as in this particular context, no. It is because abhuta tadbhava. So that which was not that is made that. Tatraiva chvi pratyayah bhavati, tatraiva gati samnya bhavati. अतः तादृशः प्रयोगः नास्ति यावदहं जानामि. रामानुजं महोदय. Okay. Dushtajanah, can we also make like Dushjanah Visheshana Purvapada Karmadharaya? You can make Dushtajanaha. Dushtaha janaha, Dushtajanaha iti bhavitum arhati. Dushjanaha iti na bhavati. Tatra dur iti upasarge, tatra rephaha eva shruyate, sakaraha na bhavati. अतः प्रादि समासः यत्र दुर् इति उपसर्गस्य अथवा प्रादेः समासः क्रियते तत्र दुर्जनः इत्येव. किन्तु दुष्टः जनः दुष्टजनः इति विशेषणपूर्वपदकर्मधारयः भवति. Then for dushtaha the pratipadikam is not dushta. Oh, dushta. दुष्ट इति पदस्य प्रातिपदिकं दुष्ट इत्येव. Okay, very good. Thank you.
अत्र अन्यः कश्चित् प्रश्नः अस्ति, प्रत्येकम् इति प्रातिसमासः वा इति। न, प्रत्येकम् इति अव्ययीभावसमासः। तद्विषये प्रायः अग्रिमवर्गे पश्यामः, तदा अस्य प्रश्नस्य उत्तरं ददामि। If that is all, I'd like to go back to that question, दशावताराः। वस्तुतः संख्यावाचकानां समासे कश्चित् क्लेशः अस्ति। It is an error to think that if wherever there is sankhya or a number in purvapada, it is not a dvigu samasa. Okay, yatra yatra purvapade sankhya asti tatra sarvatra dvigu samasaha iti na. Okay, so sankhya vachakanam, there are different kinds of samasas which are possible. Okay, so one is the dvigu samasa, which we have seen. यत्र समाहारः भवति। मया उक्तम् अन्येषु अपि अर्थेषु अस्ति द्विगुसमासः इति, किन्तु प्रसिद्धानि उदाहरणानि, when you are trying to make a group, तत्र समाहारद्विगुसमासः भवति। अद्य यानि उदाहरणानि दृष्टानि, त्रिभुवनं, पञ्चाङ्गम् इत्यादि उदाहरणानि, तत्र समाहारः अस्ति, तत्र द्विगुसमासः। यत्र समाहारः नास्ति तत्र कर्मधारय समासः अपि भवति। उदाहरणं यद् दृष्टं, दश अवताराः, दशावताराः, एतत्तु दश इति विशेषणम्, अवतार, सो a संख्या is also a kind of qualifying identity. अतः दशावताराः, पञ्चपाण्डवाः, चतुर्वेदाः, एतादृशेषु कर्मधारय समासः भवति। So where it is not a samahara, तादृशस्थले कर्मधारय समासः भवति। दश अवताराः, दशावताराः, पञ्च पाण्डवाः, पञ्चपाण्डवाः, चत्वारः वेदाः, चतुर्वेदाः इति समासः भवति। सः कर्मधारय समासः। किन्तु तत्र एकं स्मर्तव्यम्, अयं कर्मधारय समासः प्रसिद्धवस्तुषु एव भवति। उदाहरणार्थं दश अवताराः इत्युक्ते सर्वे जानीमः, मत्स्यः कूर्मः इति दश अवताराः ये प्रसिद्धाः ते एव। एवं पञ्च पाण्डवाः, so it is only referring to specific objects, so युधिष्ठिर, भीमा, नकुल etc. Similarly चतुर्वेदाः, तादृशस्थले एव कर्मधारय समासः भवति। वयं सामान्यतः वदामः, यथा पञ्च बालकाः। के पञ्च बालकाः कोऽपि न जानाति। It can be any 5 boys. It is not specifically 5 boys. तत्र समासः न भवति। Okay, केवलं सामान्यतः संख्यावाचकम् अन्यत् किमपि भवतु। सप्त नगराणि, any 7 cities, any 7, random, it's not specific. So in such cases there is no samasa. अतः पञ्चबालकानाम् इति न वक्तव्यम्, पञ्चानां बालकानां, सप्तसु नगरेषु इति पृथक् पृथक् एव प्रयोगः क्रियते। कर्मधारय समासः भवति कुत्र भवति? प्रसिद्धाः पदार्थाः यत्र सन्ति। सप्तर्षयः इत्युक्ते ते एव सप्तर्षयः। It is not any 7 sages are not सप्तर्षयः. Where it is specifically referring to famous specific things, तत्र कर्मधारय समासः भवति, अन्यत्र व्यस्तप्रयोगः एव भवति। Okay, अतः संख्यावाचकानां समाहारद्विगुः भवति, कर्मधारयः भवति, कदाचित् बहुव्रीहि समासः अपि भवति। You can also have a बहुव्रीहि samasa in case of sankhya-vachaka. For example, you have something like tripatnikaha, tisraha patnyaha yasya, he who has 3 wives, tripatnikaha ityadi bahuvrihi api bhavati. So the possibility of samasas when there is a sankhya-vachaka is, one is samahara dvigu,
second is karmadharaya, third is bahuvrihi. When it does not fall into any of these categories, that is when you don't intend a group, when it is not famous specific objects, or when it is not bahuvrihi, you have to use the sankhya vachaka separately as a separate word, and there is no samasa. Okay. Iti sangrahah sankhyaवाचकानां विषये अग्रे किमपि विशिष्य ज्ञातव्यं चेत् वक्ष्यामि. हा, सर्वत्र भवति पञ्चभूतानि इत्यत्र कर्मधारय समासः. पञ्चभूतानि पञ्चभूतानि, सप्त ऋषयः सप्त ऋषयः, प्रसिद्धानि वस्तूनि यत्र सन्ति, सो तत्र कर्मधारय समासः भवति. अन्ये केऽपि प्रश्नाः सन्ति वा? अस्ति चेत्, oh, I'm extremely sorry, I didn't note the time. Right now it's already 9:30. Very sorry. What about Panchangam? That is also specific, no? Angam. Yes, but there a group is also intended. Panchanam Anganam Samaharah. Since it a group is intended, it is Dvigu. If you don't want to make it a group, you can say Panchangani. If it is specific 5 angas, you can say Panchangani with Karmadharaya. When we are using it as Panchangam in Ekavachana, in Samahara, then it is a Samahara. Whereas in Karmadharaya, it will not be Ekavachana, it will be Bahuvachana. Okay. What kind of Karmadharaya? Visheshana Purvapada Karmadharaya. Sankhyaavachakam Visheshanam. Astu, atra sthagayamaha, shvaha pashyamaha. Gurureva gatir gurumeva bhaje, gurunaiva sahasmi namo gurave. Na guroh paramam shishurasmi guror matirasti gurau mama pahi guro.